श्रीचन्द्रस्तोत्रम् श्वेतवर्णं शशिधरं शीतरश्मिं मनोहरं नमामि शशिनं देवं जगतां शान्तिकारकं दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शीतलं देवं सर्वलोकनमस्कृतं शुभ्रांशुं शुभदं देवं सुधामृतनिधिं प्रभुं ताराधिपं चन्द्रमसं प्रणमामि पुनः पुनः रोहिणी प्रियसंगम तम ज्योत्सनावीतानकारकं नक्षत्रनाथम देवेशं नमामि शशिनं विभुं कलाधरं कलानाथं कालचक्रप्रवर्तकं सर्वभावप्रकाशं तं नमामि सोममीश्वरम् औषधीनां पतिं देवं जीवनस्य प्रदायकं मनः शुद्धिकरं सौम्यं नमामि शीतदीधितिं शशाङ्कं शशिनं शान्तं शरण्यं करुणानिधिं भक्तवत्सलमीडेयं नमामि चन्द्रमण्डलं सुधामयकरं देवं सुमनोभिलषप्रदं शुभप्रदं शुभं शान्तं नमामि हिमकिरणं दिव्यदेहं दयासारं दिगन्तप्रकाशकम् अज्ञानतिमिरध्वंसं नमामि रजनीपतिं सर्वदेवमयं शान्तं सर्वलोकैकपूजितं विश्वस्य नाथं सौम्यं तं नमामि निशाकरं धरणीधर संजातं धैर्यदं धैर्यवर्धनं कल्याणप्रमदादित्य बन्धुं वन्दे शशिधरं सौम्यरूपं सुमुखं तं सुशीलं शान्तिदायकं भवरोगहरं देवं नमामि चन्द्रमण्डलं मृगाङ्कं मृदुलं शान्तं मन्दहासं मनोहरं सर्वकामप्रदं देवं नमामि शीतरश्मिं ज्योत्सनाजालवीतानं तं जगत्प्रकाशकारकं तिमिरापहं चन्द्रं तं नमामि करुणानिधिं शुभ्रतेजः प्रकाशं तं शीतलांशुं दयापरं शरणागतपालं तं नमामि चन्द्रमौलिं कालज्ञं कर्मसाक्षिणं कर्तारं कालरूपिणं जीवनप्रेरकं देवं नमामि सोममीश्वरम् अमृतस्य निधिं देवं अमराणां हितैषिणं भुक्तिमुक्तिप्रदं सौम्यं नमामि शशिनं विभुं विश्वात्मानं विश्वनाथं विश्वाधारं सनातनं सर्वसाक्षिणमव्यक्तं नमामि चन्द्रमण्डलं दयामयं दीनबन्धुं दुःखनाशनकारकं सर्वशत्रुहरं शान्तं नमामि शीतदीधितिं कल्याणगुणसम्पन्नं करुणारससागरं शुभमङ्गलदं देवं नमामि रजनीपतिं श्वेतवर्णं शशिधरं शीतरश्मिं मनोहरं नमामि शशिनं देवं जगतां शान्तिकारकं दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शीतलं देवं सर्वलोकनमस्कृतं शुभ्रांशुं शुभदं देवं सुधामृतनिधिं प्रभुं ताराधिपं चन्द्रमसं प्रणमामि पुनः पुनः रोहिणी प्रियसंगम तं ज्योत्सनावीतानकारकं नक्षत्रनाथं देवेशं नमामि शशिनं विभुं कलाधरं कलानाथं कालचक्रप्रवर्तकं सर्वभावप्रकाशं तं नमामि सोममीश्वरम् औषधीनां पतिं देवं जीवनस्य प्रदायकं मनः शुद्धिकरं सौम्यं नमामि शीतदीधितिं शशाङ्कं शशिनं शान्तं शरण्यं करुणानिधिं भक्तवत्सलमीडेयं नमामि चन्द्रमण्डलं सुधामयकरं देवं सुमनोभिलषप्रदं शुभप्रदं शुभं शान्तं नमामि हिमकिरणं दिव्यदेहं दयासारं दिगन्तप्रकाशकम् अज्ञानतिमिरध्वंसं नमामि रजनीपतिं सर्वदेवमयं शान्तं सर्वलोकैकपूजितं विश्वस्य नाथं सौम्यं तं नमामि निशाकरं धरणीधर संजातं धैर्यदं धैर्यवर्धनं कल्याणप्रमदादित्य बन्धुं वन्दे शशिधरं सौम्यरूपं सुमुखं तं सुशीलं शान्तिदायकं भवरोगहरं देवं नमामि चन्द्रमण्डलं मृगाङ्कं मृदुलं शान्तं मन्दहासं मनोहरं सर्वकामप्रदं देवं नमामि शीतरश्मिं ज्योत्सनाजालवीतानं
तं जगत्प्रकाशकारकं तिमिरापहं चन्द्रं तं नमामि करुणानिधिं शुभ्रतेजः प्रकाशं तं शीतलांशुं दयापरं शरणागतपालं तं नमामि चन्द्रमौलिं कालज्ञं कर्मसाक्षिणं कर्तारं कालरूपिणं जीवनप्रेरकं देवं नमामि सोममीश्वरम् अमृतस्य निधिं देवम् अमराणां हितैषिणं भुक्तिमुक्तिप्रदं सौम्यं नमामि शशिनं विभुं विश्वात्मानं विश्वनाथं विश्वाधारं सनातनं सर्वसाक्षिणमव्यक्तं नमामि चन्द्रमण्डलं दयामयं दीनबन्धुं दुःखनाशनकारकं सर्वशत्रुहरं शान्तं नमामि सीतदीधितिं कल्याणगुणसम्पन्नं करुणारससागरं शुभमङ्गलदं देवं नमामि रजनीपतिं श्वेतवर्णं शशिधरं शीतरश्मिं मनोहरं नमामि शशिनं देवं जगतां शान्तिकारकं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शीतलं देवं सर्वलोकनमस्कृतं शुभ्रांशुं शुभदं देवं सुधामृतनिधिं प्रभुं ताराधिपं चन्द्रमसं प्रणमामि पुनः पुनः रोहिणी प्रियसङ्गं तं ज्योत्सनावीतानकारकं नक्षत्रनाथं देवेशं नमामि शशिनं विभुं कलाधरं कलानाथं कालचक्रप्रवर्तकं सर्वभावप्रकाशं तं नमामि सोममीश्वरम् औषधीनां पतिं देवं जीवनस्य प्रदायकं मनः शुद्धीकरं सौम्यं नमामि शीतदीधितिं शशाङ्कं शशिनं शान्तं शरण्यं करुणानिधिं भक्तवत्सलमीडेयं नमामि चन्द्रमण्डलं सुधामयकरं देवं सुमनोभिलषप्रदं शुभप्रदं शुभं शान्तं नमामि हिमकिरणं दिव्यदेहं दयासारं दिगन्तप्रकाशकम् अज्ञानतिमिरध्वंसं नमामि रजनीपतिं सर्वदेवमयं शान्तं सर्वलोकैकपूजितं विश्वस्य नाथं सौम्यं तं नमामि निशाकरं धरणीधरसंजातं धैर्यदं धैर्यवर्धनं कल्याणप्रमदादित्य बन्धुं वन्दे शशिधरं सौम्यरूपं सुमुखं तं सुशीलं शान्तिदायकं भवरोगहरं देवं नमामि चन्द्रमण्डलं मृगाङ्कं मृदुलं शान्तं मन्दहासं मनोहरं सर्वकामप्रदं देवं नमामि शीतरश्मिं ज्योत्सनाजालवीतानं तं जगत्प्रकाशकारकं तिमिरापहं चन्द्रं तं नमामि करुणानिधिं शुभ्रतेजः प्रकाशं तं शीतलांशुं दयापरं शरणागतपालं तं नमामि चन्द्रमौलिं कालज्ञं कर्मसाक्षिणं कर्तारं कालरूपिणं जीवनप्रेरकं देवं नमामि सोममीश्वरम् अमृतस्य निधिं देवम् अमराणां हितैषिणं भुक्तिमुक्तिप्रदं सौम्यं नमामि शशिनं विभुं विश्वात्मानं विश्वनाथं विश्वाधारं सनातनं सर्वसाक्षिणमव्यक्तं नमामि चन्द्रमण्डलं दयामयं दीनबन्धुं दुःखनाशनकारकं सर्वशत्रुहरं शान्तं नमामि सीतदीधितिं कल्याणगुणसम्पन्नं करुणारससागरं शुभमङ्गलदं देवं नमामि रजनीपतिं श्वेतवर्णं शशिधरं शीतरश्मिं मनोहरं नमामि शशिनं देवं जगतां शान्तिकारकं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शीतलं देवं सर्वलोकनमस्कृतं शुभ्रांशुं शुभदं देवं सुधामृतनिधिं प्रभुं ताराधिपं चन्द्रमसं प्रणमामि पुनः पुनः रोहिणी प्रियसङ्गं तं ज्योत्सनावीतानकारकं नक्षत्रनाथं देवेशं नमामि शशिनं विभुं कलाधरं कलानाथं कालचक्रप्रवर्तकं सर्वभावप्रकाशं तं नमामि सोममीश्वरम् औषधीनां पतिं देवं जीवनस्य प्रदायकं मनः शुद्धीकरं सौम्यं नमामि शीतदीधितिं शशाङ्कं शशिनं शान्तं शरण्यं करुणानिधिं भक्तवत्सलमीडेयं नमामि चन्द्रमण्डलं
सुधामयकरं देवं सुमनोऽभिलषप्रदं शुभप्रदं शुभं शान्तं नमामि हिमकिरणं दिव्यदेहं दयासारं दिगन्तप्रकाशकम् अज्ञानतिमिरध्वंसं नमामि रजनीपतिं सर्वदेवमयं शान्तं सर्वलोकैकपूजितं विश्वस्य नाथं सौम्यं तं नमामि निशाकरं धरणीधर संजातं धैर्यदं धैर्यवर्धनं कल्याणप्रमदादित्य बन्धुं वन्दे शशिधरं सौम्यरूपं सुमुखं तं सुशीलं शान्तिदायकं भवरोगहरं देवं नमामि चन्द्रमण्डलं मृगाङ्कं मृदुलं शान्तं मन्दहासं मनोहरं सर्वकामप्रदं देवं नमामि शीतरश्मिं ज्योत्स्नाजालवीतानं तं जगत्प्रकाशकारकं तिमिरापहं चन्द्रं तं नमामि करुणानिधिं शुभ्रतेजः प्रकाशं तं शीतलांशुं दयापरं शरणागतपालं तं नमामि चन्द्रमौलिं कालज्ञं कर्मसाक्षिणं कर्तारं कालरूपिणं जीवनप्रेरकं देवं नमामि सोममीश्वरम् अमृतस्य निधिं देवम् अमराणां हितैषिणं भुक्तिमुक्तिप्रदं सौम्यं नमामि शशिनं विभुं विश्वात्मानं विश्वनाथं विश्वाधारं सनातनं सर्वसाक्षिणमव्यक्तं नमामि चन्द्रमण्डलं दयामयं दीनबन्धुं दुःखनाशनकारकं सर्वशत्रुहरं शान्तं नमामि शीतदीधितिं कल्याणगुणसम्पन्नं करुणारससागरं शुभमङ्गलदं देवं नमामि रजनीपतिं श्वेतवर्णं शशिधरं शीतरश्मिं मनोहरं नमामि शशिनं देवं जगतां शान्तिकारकं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शीतलं देवं सर्वलोकनमस्कृतं शुभ्रांशुं शुभदं देवं सुधामृतनिधिं प्रभुं ताराधिपं चन्द्रमसं प्रणमामि पुनः पुनः रोहिणी प्रियसङ्गं तं ज्योत्स्नावीतानकारकं नक्षत्रनाथं देवेशं नमामि शशिनं विभुं कलाधरं कलानाथं कालचक्रप्रवर्तकं सर्वभावप्रकाशं तं नमामि सोममीश्वरम् औषधीनां पतिं देवं जीवनस्य प्रदायकं मनः शुद्धीकरं सौम्यं नमामि शीतदीधितिं शशाङ्कं शशिनं शान्तं शरण्यं करुणानिधिं भक्तवत्सलमीडेयं नमामि चन्द्रमण्डलं सुधामयकरं देवं सुमनोऽभिलषप्रदं शुभप्रदं शुभं शान्तं नमामि हिमकिरणं दिव्यदेहं दयासारं दिगन्तप्रकाशकम् अज्ञानतिमिरध्वंसं नमामि रजनीपतिं सर्वदेवमयं शान्तं सर्वलोकैकपूजितं विश्वस्य नाथं सौम्यं तं नमामि निशाकरं धरणीधर संजातं धैर्यदं धैर्यवर्धनं कल्याणप्रमदादित्य बन्धुं वन्दे शशिधरं सौम्यरूपं सुमुखं तं सुशीलं शान्तिदायकं भवरोगहरं देवं नमामि चन्द्रमण्डलं मृगाङ्कं मृदुलं शान्तं मन्दहासं मनोहरं सर्वकामप्रदं देवं नमामि शीतरश्मिं ज्योत्स्नाजालवीतानं तं जगत्प्रकाशकारकं तिमिरापहं चन्द्रं तं नमामि करुणानिधिं शुभ्रतेजः प्रकाशं तं शीतलांशुं दयापरं शरणागतपालं तं नमामि चन्द्रमौलिं कालज्ञं कर्मसाक्षिणं कर्तारं कालरूपिणं जीवनप्रेरकं देवं नमामि सोममीश्वरम् अमृतस्य निधिं देवम् अमराणां हितैषिणं भुक्तिमुक्तिप्रदं सौम्यं नमामि शशिनं विभुं विश्वात्मानं विश्वनाथं विश्वाधारं सनातनं सर्वसाक्षिणमव्यक्तं नमामि चन्द्रमण्डलं दयामयं दीनबन्धुं दुःखनाशनकारकं सर्वशत्रुहरं शान्तं नमामि शीतदीधितिं कल्याणगुणसम्पन्नं करुणारससागरं शुभमङ्गलदं देवं नमामि रजनीपतिं श्वेतवर्णं शशिधरं शीतरश्मिं मनोहरं नमामि शशिनं देवं जगतां शान्तिकारकं
दधि संकतुषाराभं क्षीरोदार्णवसंभवम् नमामि शीतलं देवं सर्वलोकनमस्कृतं शुभ्रांशुं शुभदं देवं सुधामृतनिधिं प्रभुं ताराधिपं चन्द्रमसं प्रणमामि पुनः पुनः रोहिणी प्रियसंगं तं ज्योत्सनावीतानकारकं नक्षत्रनाथं देवेशं नमामि शशिनं विभुं कलाधरं कलानाथं कालचक्रप्रवर्तकं सर्वभावप्रकाशं तं नमामि सोममीश्वरम् औषधीनां पतिं देवं जीवनस्य प्रदायकं मनः शुद्धीकरं सौम्यं नमामि शीतदीधितिं शशाङ्कं शशिनं शान्तं शरण्यं करुणानिधिं भक्तवत्सलमीडेयं नमामि चन्द्रमण्डलं सुधामयकरं देवं सुमनोभिलषप्रदं शुभप्रदं शुभं शान्तं नमामि हिमकिरणं दिव्यदेहं दयासारं दिगन्तप्रकाशकम् अज्ञानतिमिरध्वंसं नमामि रजनीपतिं सर्वदेवमयं शान्तं सर्वलोकैकपूजितं विश्वस्य नाथं सौम्यं तं नमामि निशाकरं धरणीधर संजातं धैर्यदं धैर्यवर्धनं कल्याणप्रमदादित्य बन्धुं वन्दे शशिधरं सौम्यरूपं सुमुखं तं सुशीलं शान्तिदायकं भवरोगहरं देवं नमामि चन्द्रमण्डलं मृगाङ्कं मृदुलं शान्तं मन्दहासं मनोहरं सर्वकामप्रदं देवं नमामि शीतरश्मिं ज्योत्स्नाजालवीतानं तं जगत्प्रकाशकारकं तिमिरापहं चन्द्रं तं नमामि करुणानिधिं शुभ्रतेजः प्रकाशं तं शीतलांशुं दयापरं शरणागतपालं तं नमामि चन्द्रमौलिं कालज्ञं कर्मसाक्षिणं कर्तारं कालरूपिणं जीवनप्रेरकं देवं नमामि सोममीश्वरम् अमृतस्य निधिं देवं अमराणां हितैषिणं भुक्तिमुक्तिप्रदं सौम्यं नमामि शशिनं विभुं विश्वात्मानं विश्वनाथं विश्वाधारं सनातनं सर्वसाक्षिणमव्यक्तं नमामि चन्द्रमण्डलं दयामयं दीनबन्धुं दुःखनाशनकारकं सर्वशत्रुहरं शान्तं नमामि शीतदीधितिं कल्याणगुणसम्पन्नं करुणारससागरं शुभमङ्गलदं देवं नमामि रजनीपतिं श्वेतवर्णं शशिधरं शीतरश्मिं मनोहरं नमामि शशिनं देवं जगतां शान्तिकारकं दधि संकतुषाराभं क्षीरोदार्णवसंभवं नमामि शीतलं देवं सर्वलोकनमस्कृतं शुभ्रांशुं शुभदं देवं सुधामृतनिधिं प्रभुं ताराधिपं चन्द्रमसं प्रणमामि पुनः पुनः रोहिणी प्रियसंगं तं ज्योत्स्नावीतानकारकं नक्षत्रनाथं देवेशं नमामि शशिनं विभुं कलाधरं कलानाथं कालचक्रप्रवर्तकं सर्वभावप्रकाशं तं नमामि सोममीश्वरम् औषधीनां पतिं देवं जीवनस्य प्रदायकं मनः शुद्धीकरं सौम्यं नमामि शीतदीधितिं शशाङ्कं शशिनं शान्तं शरण्यं करुणानिधिं भक्तवत्सलमीडेयं नमामि चन्द्रमण्डलं सुधामयकरं देवं सुमनोभिलषप्रदं शुभप्रदं शुभं शान्तं नमामि हिमकिरणं दिव्यदेहं दयासारं दिगन्तप्रकाशकम् अज्ञानतिमिरध्वंसं नमामि रजनीपतिं सर्वदेवमयं शान्तं सर्वलोकैकपूजितं विश्वस्य नाथं सौम्यं तं नमामि निशाकरं धरणीधर संजातं धैर्यदं धैर्यवर्धनं कल्याणप्रमदादित्य बन्धुं वन्दे शशिधरं सौम्यरूपं सुमुखं तं सुशीलं शान्तिदायकं भवरोगहरं देवं नमामि चन्द्रमण्डलं मृगाङ्कं मृदुलं शान्तं मन्दहासं मनोहरं सर्वकामप्रदं देवं नमामि शीतरश्मिं ज्योत्स्नाजालवीतानं तं जगत्प्रकाशकारकं तिमिरापहं चन्द्रं तं नमामि करुणानिधिं शुभ्रतेजः प्रकाशं तं
शीतलांशुं दयापरं शरणागतपालं तं नमामि चन्द्रमौलिं कालज्ञं कर्मसाक्षिणं कर्तारं कालरूपिणं जीवनप्रेरकं देवं नमामि सोममीश्वरम् अमृतस्य निधिं देवम् अमराणां हितैषिणं भुक्तिमुक्तिप्रदं सौम्यं नमामि शशिनं विभुं विश्वात्मानं विश्वनाथं विश्वाधारं सनातनं सर्वसाक्षिणमव्यक्तं नमामि चन्द्रमण्डलं दयामयं दीनबन्धुं दुःखनाशनकारकं सर्वशत्रुहरं शान्तं नमामि शीतदीधितिं कल्याणगुणसम्पन्नं करुणारससागरं शुभमङ्गलदं देवं नमामि रजनीपतिं श्वेतवर्णं शशिधरं शीतरश्मिं मनोहरं नमामि शशिनं देवं जगतां शान्तिकारकं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शीतलं देवं सर्वलोकनमस्कृतं शुभ्रांशुं शुभदं देवं सुधामृतनिधिं प्रभुं ताराधिपं चन्द्रमसं प्रणमामि पुनः पुनः रोहिणी प्रियसङ्गं तं ज्योत्स्नावीतानकारकं नक्षत्रनाथं देवेशं नमामि शशिनं विभुं कलाधरं कलानाथं कालचक्रप्रवर्तकं सर्वभावप्रकाशं तं नमामि सोममीश्वरम् औषधीनां पतिं देवं जीवनस्य प्रदायकं मनः शुद्धीकरं सौम्यं नमामि शीतदीधितिं शशाङ्कं शशिनं शान्तं शरण्यं करुणानिधिं भक्तवत्सलमीडेयं नमामि चन्द्रमण्डलं सुधामयकरं देवं सुमनोभिलषप्रदं शुभप्रदं शुभं शान्तं नमामि हिमकिरणं दिव्यदेहं दयासारं दिगन्तप्रकाशकम् अज्ञानतिमिरध्वंसं नमामि रजनीपतिं सर्वदेवमयं शान्तं सर्वलोकैकपूजितं विश्वस्य नाथं सौम्यं तं नमामि निशाकरं धरणीधरसंजातं धैर्यदं धैर्यवर्धनं कल्याणप्रमदादित्य बन्धुं वन्दे शशिधरं सौम्यरूपं सुमुखं तं सुशीलं शान्तिदायकं भवरोगहरं देवं नमामि चन्द्रमण्डलं मृगाङ्कं मृदुलं शान्तं मन्दहासं मनोहरं सर्वकामप्रदं देवं नमामि शीतरश्मिं ज्योत्स्नाजालवीतानं तं जगत्प्रकाशकारकं तिमिरापहं चन्द्रं तं नमामि करुणानिधिं शुभ्रतेजः प्रकाशं तं शीतलांशुं दयापरं शरणागतपालं तं नमामि चन्द्रमौलिं कालज्ञं कर्मसाक्षिणं कर्तारं कालरूपिणं जीवनप्रेरकं देवं नमामि सोममीश्वरम् अमृतस्य निधिं देवम् अमराणां हितैषिणं भुक्तिमुक्तिप्रदं सौम्यं नमामि शशिनं विभुं विश्वात्मानं विश्वनाथं विश्वाधारं सनातनं सर्वसाक्षिणमव्यक्तं नमामि चन्द्रमण्डलं दयामयं दीनबन्धुं दुःखनाशनकारकं सर्वशत्रुहरं शान्तं नमामि शीतदीधितिं कल्याणगुणसम्पन्नं करुणारससागरं शुभमङ्गलदं देवं नमामि रजनीपतिं श्वेतवर्णं शशिधरं शीतरश्मिं मनोहरं नमामि शशिनं देवं जगतां शान्तिकारकं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शीतलं देवं सर्वलोकनमस्कृतं शुभ्रांशुं शुभदं देवं सुधामृतनिधिं प्रभुं ताराधिपं चन्द्रमसं प्रणमामि पुनः पुनः रोहिणी प्रियसङ्गं तं ज्योत्स्नावीतानकारकं नक्षत्रनाथं देवेशं नमामि शशिनं विभुं कलाधरं कलानाथं कालचक्रप्रवर्तकं सर्वभावप्रकाशं तं नमामि सोममीश्वरम् औषधीनां पतिं देवं जीवनस्य प्रदायकं मनः शुद्धीकरं सौम्यं नमामि शीतदीधितिं शशाङ्कं शशिनं शान्तं शरण्यं करुणानिधिं भक्तवत्सलमीडेयं नमामि चन्द्रमण्डलं सुधामयकरं देवं सुमनोभिलषप्रदं शुभप्रदं शुभं शान्तं नमामि हिमकिरणं दिव्यदेहं दयासारं
दिगन्तप्रकाशकम् अज्ञानतिमिरध्वंसम् नमामि रजनीपतिम् सर्वदेवमयं शान्तं सर्वलोकैकपूजितं विश्वस्य नाथं सौम्यं तं नमामि निशाकरम् धरणीधर संजातं धैर्यदं धैर्यवर्धनं कल्याणप्रमदादित्य बन्धुं वन्दे शशिधरं सौम्यरूपं सुमुखं तं सुशीलं शान्तिदायकं भवरोगहरं देवं नमामि चन्द्रमण्डलं मृगाङ्कं मृदुलं शान्तं मन्दहासं मनोहरं सर्वकामप्रदं देवं नमामि शीतरश्मिं ज्योत्स्नाजालवीतानं तं जगत्प्रकाशकारकं तिमिरापहं चन्द्रं तं नमामि करुणानिधिं शुभ्रतेजः प्रकाशं तं शीतलांशुं दयापरं शरणागतपालं तं नमामि चन्द्रमौलिं कालज्ञं कर्मसाक्षिणं कर्तारं कालरूपिणं जीवनप्रेरकं देवं नमामि सोममीश्वरम् अमृतस्य निधिं देवम् अमराणां हितैषिणं भुक्तिमुक्तिप्रदं सौम्यं नमामि शशिनं विभुं विश्वात्मानं विश्वनाथं विश्वाधारं सनातनं सर्वसाक्षिणमव्यक्तं नमामि चन्द्रमण्डलं दयामयं दीनबन्धुं दुःखनाशनकारकं सर्वशत्रुहरं शान्तं नमामि शीतदीधितिं कल्याणगुणसम्पन्नं करुणारससागरं शुभमङ्गलदं देवं नमामि रजनीपतिं श्वेतवर्णं शशिधरं शीतरश्मिं मनोहरं नमामि शशिनं देवं जगतां शान्तिकारकं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शीतलं देवं सर्वलोकनमस्कृतं शुभ्रांशुं शुभदं देवं सुधामृतनिधिं प्रभुं ताराधिपं चन्द्रमसं प्रणमामि पुनः पुनः रोहिणी प्रियसङ्गं तं ज्योत्स्नावीतानकारकं नक्षत्रनाथं देवेशं नमामि शशिनं विभुं कलाधरं कलानाथं कालचक्रप्रवर्तकं सर्वभावप्रकाशं तं नमामि सोममीश्वरम् औषधीनां पतिं देवं जीवनस्य प्रदायकं मनः शुद्धीकरं सौम्यं नमामि शीतदीधितिं शशाङ्कं शशिनं शान्तं शरण्यं करुणानिधिं भक्तवत्सलमीडेयं नमामि चन्द्रमण्डलं सुधामयकरं देवं सुमनोभिलषप्रदं शुभप्रदं शुभं शान्तं नमामि हिमकिरणं दिव्यदेहं दयासारं दिगन्तप्रकाशकम् अज्ञानतिमिरध्वंसं नमामि रजनीपतिं सर्वदेवमयं शान्तं सर्वलोकैकपूजितं विश्वस्य नाथं सौम्यं तं नमामि निशाकरं धरणीधर संजातं धैर्यदं धैर्यवर्धनं कल्याणप्रमदादित्य बन्धुं वन्दे शशिधरं सौम्यरूपं सुमुखं तं सुशीलं शान्तिदायकं भवरोगहरं देवं नमामि चन्द्रमण्डलं मृगाङ्कं मृदुलं शान्तं मन्दहासं मनोहरं सर्वकामप्रदं देवं नमामि शीतरश्मिं ज्योत्स्नाजालवीतानं तं जगत्प्रकाशकारकं तिमिरापहं चन्द्रं तं नमामि करुणानिधिं शुभ्रतेजः प्रकाशं तं शीतलांशुं दयापरं शरणागतपालं तं नमामि चन्द्रमौलिं कालज्ञं कर्मसाक्षिणं कर्तारं कालरूपिणं जीवनप्रेरकं देवं नमामि सोममीश्वरम् अमृतस्य निधिं देवम् अमराणां हितैषिणं भुक्तिमुक्तिप्रदं सौम्यं नमामि शशिनं विभुं विश्वात्मानं विश्वनाथं विश्वाधारं सनातनं सर्वसाक्षिणमव्यक्तं नमामि चन्द्रमण्डलं दयामयं दीनबन्धुं दुःखनाशनकारकं सर्वशत्रुहरं शान्तं नमामि शीतदीधितिं कल्याणगुणसम्पन्नं करुणारससागरं शुभमङ्गलदं देवं नमामि रजनीपतिं श्वेतवर्णं शशिधरं शीतरश्मिं मनोहरं नमामि शशिनं देवं जगतां शान्तिकारकं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शीतलं देवं सर्वलोकनमस्कृतं शुभ्रांशुं शुभदं देवं
सुधामृतनिधिं प्रभुं ताराधिपं चन्द्रमसं प्रणमामि पुनः पुनः। रोहिणी प्रियसङ्गं तं ज्योत्स्नावीतानकारकं नक्षत्रनाथं देवेशं नमामि शशिनं विभुं। कलाधरं कलानाथं कालचक्रप्रवर्तकं सर्वभावप्रकाशं तं नमामि सोममीश्वरम्। औषधीनां पतिं देवं जीवनस्य प्रदायकं मनः शुद्धीकरं सौम्यं नमामि शीतदीधितिं। शशाङ्कं शशिनं शान्तं शरण्यं करुणानिधिं भक्तवत्सलमीडेयं नमामि चन्द्रमण्डलं। सुधामयकरं देवं सुमनोभिलषप्रदं शुभप्रदं शुभं शान्तं नमामि हिमकिरणं। दिव्यदेहं दयासारं दिगन्तप्रकाशकं अज्ञानतिमिरध्वंसं नमामि रजनीपतिं। सर्वदेवमयं शान्तं सर्वलोकैकपूजितं विश्वस्य नाथं सौम्यं तं नमामि निशाकरं। धरणीधर संजातं धैर्यदं धैर्यवर्धनं कल्याणप्रमदादित्य बन्धुं वन्दे शशिधरं। सौम्यरूपं सुमुखं तं सुशीलं शान्तिदायकं भवरोगहरं देवं नमामि चन्द्रमण्डलं। मृगाङ्कं मृदुलं शान्तं मन्दहासं मनोहरं सर्वकामप्रदं देवं नमामि शीतरश्मिं। ज्योत्स्नाजालवीतानं तं जगत्प्रकाशकारकं तिमिरापहं चन्द्रं तं नमामि करुणानिधिं। शुभ्रतेजः प्रकाशं तं शीतलांशुं दयापरं शरणागतपालं तं नमामि चन्द्रमौलिं। कालज्ञं कर्मसाक्षिणं कर्तारं कालरूपिणं जीवनप्रेरकं देवं नमामि सोममीश्वरम्। अमृतस्य निधिं देवं अमराणां हितैषिणं भुक्तिमुक्तिप्रदं सौम्यं नमामि शशिनं विभुं। विश्वात्मानं विश्वनाथं विश्वाधारं सनातनं सर्वसाक्षिणमव्यक्तं नमामि चन्द्रमण्डलं। दयामयं दीनबन्धुं दुःखनाशनकारकं सर्वशत्रुहरं शान्तं नमामि शीतदीधितिं। कल्याणगुणसम्पन्नं करुणारससागरं शुभमङ्गलदं देवं नमामि रजनीपतिं। श्वेतवर्णं शशिधरं शीतरश्मिं मनोहरं नमामि शशिनं देवं जगतां शान्तिकारकं। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शीतलं देवं सर्वलोकनमस्कृतं। शुभ्रांशुं शुभदं देवं सुधामृतनिधिं प्रभुं ताराधिपं चन्द्रमसं प्रणमामि पुनः पुनः। रोहिणी प्रियसङ्गं तं ज्योत्स्नावीतानकारकं नक्षत्रनाथं देवेशं नमामि शशिनं विभुं। कलाधरं कलानाथं कालचक्रप्रवर्तकं सर्वभावप्रकाशं तं नमामि सोममीश्वरम्। औषधीनां पतिं देवं जीवनस्य प्रदायकं मनः शुद्धीकरं सौम्यं नमामि शीतदीधितिं। शशाङ्कं शशिनं शान्तं शरण्यं करुणानिधिं भक्तवत्सलमीडेयं नमामि चन्द्रमण्डलं। सुधामयकरं देवं सुमनोभिलषप्रदं शुभप्रदं शुभं शान्तं नमामि हिमकिरणं। दिव्यदेहं दयासारं दिगन्तप्रकाशकं अज्ञानतिमिरध्वंसं नमामि रजनीपतिं। सर्वदेवमयं शान्तं सर्वलोकैकपूजितं विश्वस्य नाथं सौम्यं तं नमामि निशाकरं। धरणीधर संजातं धैर्यदं धैर्यवर्धनं कल्याणप्रमदादित्य बन्धुं वन्दे शशिधरं। सौम्यरूपं सुमुखं तं सुशीलं शान्तिदायकं भवरोगहरं देवं नमामि चन्द्रमण्डलं। मृगाङ्कं मृदुलं शान्तं मन्दहासं मनोहरं सर्वकामप्रदं देवं नमामि शीतरश्मिं। ज्योत्स्नाजालवीतानं तं जगत्प्रकाशकारकं तिमिरापहं चन्द्रं तं नमामि करुणानिधिं। शुभ्रतेजः प्रकाशं तं शीतलांशुं दयापरं शरणागतपालं तं नमामि चन्द्रमौलिं। कालज्ञं कर्मसाक्षिणं कर्तारं कालरूपिणं
जीवनप्रेरकं देवं नमामि सोममीश्वरम् अमृतस्य निधिं देवम् अमराणां हितैषिणं भुक्तिमुक्तिप्रदं सौम्यं नमामि शशिनं विभुं विश्वात्मानं विश्वनाथं विश्वाधारं सनातनं सर्वसाक्षिणमव्यक्तं नमामि चन्द्रमण्डलं दयामयं दीनबन्धुं दुःखनाशनकारकं सर्वशत्रुहरं शान्तं नमामि सीतदीधितिं कल्याणगुणसम्पन्नं करुणारससागरं शुभमङ्गलदं देवं नमामि रजनीपतिम् इति श्री चन्द्रस्तोत्रं सम्पूर्णम्।